ॐ श्रीमहालक्ष्मी अष्टोत्रम् ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्याय नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विबुद्ध्यै नमः ॐ सुरुभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचै नमः ॐ पद्मलयायै नमः ॐ पद्मायै नमः ॐ सुहृत्यै नमः ॐ स्वाहायै नमः ॐ सुधायै नमः ॐ स्वाधाय नमः ॐ धन्याय नमः ॐ हिरण्यमय नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभवायै नमः ॐ आदित्यायै नमः ॐ दीत्यै नमः ॐ दीप्ताय नमः ॐ वसुधाय नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्ताय नमः ॐ कामाक्ष्यै नमः ॐ क्रोधसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः

ओम पद्म प्रियाये नमः ओम पद्म हस्ताये नमः ओम पद्म आक्षे नमः ॐ पद्म सुंदर्ये नमः ओम पद्म आत्मवाये नमः ॐ पद्म सुखे नमः ओम पद्म नाभप्रियाये नमः ओम रमाये नमः ओम पद्म मालधराये नमः ॐ देव्ये नमः ओम पत् नम ओं पदंधा नम ओं पुण्यगंधा नम ओं सुप्रसन्ना नम ओं प्रसादाभिमुख नम ओ नम ओं चंद्रवदनाय नम ओं चंद्रा नम ओं चंद्रसगोदर्य नम ओं चतुर्भुजा नम ಓಂ ಚಂದ್ರ ನಮಃ ಓಂ ಇಂದ್ರಾ ನಮಃ ಓಂ ಇಂದ್ರ ಇಂದ್ರಶೀತಾ ನಮಃ ಓಂ ಆಗಾದ ಜನನ್ಯ ನಮಃ ಓಂ ಉಷ್ಟೈ ನಮಃ ಓಂ ಶಿವಾಂ ನಮಃ ಓಂ ಸತ್ಯೈ ನಮಃ ಓಂ ವಿಮಲಾಯ ನಮಃ ಓಂ ವಿಶ್ವಜನನ್ಯ ನಮಃ ಓಂ ತುಷ್ಟ್ಯಯ ನಮಃ ॐ दारिद्रनाथिन्यै नमः ॐ प्रदिपुष्करण्यै नमः ॐ शान्ताय नमः ॐ शुक्लमाळ्याम्बराय नमः ॐ श्रद्ध नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयाय नमः ॐ वरारोहाय नमः ॐ यशस्विन्यै नमः ॐ वसुधराय नमः ॐ उदाराङ्ग्याय नमः ॐ हरिण्ये नमः ॐ हेममालिन्यै नमः ॐ धनधान्यगायै नमः ॐ शिदाय नमः ॐ श्रेणसोम्यायै नमः ॐ शुभप्रदायै नमः ॐ निभवेशमदगनन्दायै नमः ॐ वरलक्ष्मी नमः ॐ वसुप्रदायै नमः ॐ सुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयायै नमः ॐ मङ्गलादेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्षै नमः ॐ नारायणसमाश्रितायै नमः ॐ दरिद्रवासिन्यै नमः ॐ देव्यै नमः ॐ सर्वोभद्रववारिण्यै नमः ॐ नवगोर्यै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकलाज्ञानसम्भन्यै नमः ॐ भुवनेश्वर्यै नमः ॐ श्रीवरलक्ष्म्यै नमः ॐ महादेव्यै च विद्महे विष्णुपद्मी च धीमहि तन्नो लक्ष्मी प्रचोदयात् इति महालक्ष्मी अष्टोत्तरं सम्पूर्णम्